तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् अथ शब्दानुशासनम् अथ माहेश्वराणि सूत्राणि ലണ്ണം ചൈ ഘടദശ് ചവഘടദശ് ഖവ ചടത ചടത കപൈ ഷട്സല് മാഹേശ്വരാണി സൂത്രാണി അഥ അഷ്ടാധ്യായി സൂത്രപാഠ അഷ്ടമോധ്യായ ചതുർത്ഥ പാദ കല്യാണി प्रशाभ्याम नोन समान पदे प्रशाभ्याम नोन समान पदे प्रशाभ्याम नोन समान पदे अटकुपवानुम व्यवायेपि अटकुपवानुम व्यवायेपि अटकुपवानुम व्यवायेपि पूर्वपदात् संज्ञायामगः पूर्वपदात् संज्ञायामगः पूर्वपदात् संज्ञायामगः वनं पुरा गामिश्वका सिद्धका शारिका कोटराग्रेभ्यः वनं पुरा गामिश्वका सिद्धका शारिका कोटराग्रेभ्यः वनं पुरगामिश्रका सिद्धका शारिका कोटराग्रेभ्यः प्रनिरन्तःसरेक्षुप्लक्षाम्रकार्ष्यकदिरपियूक्षाभ्यो असंज्ञायामपि प्रनिरन्तःसरेक्षुप्लक्षाम्र क्षाम्रकार्ष्यखदिर पीयूषाभ्यो संज्ञायामपि प्रनिरन्तःसरेक्षुप्लक्षाम्रकार्ष्यखदिर पीयूषाभ्यो संज्ञायामपि विभाषौषधिवनस्पतिभ्यः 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 अन्होदन्तात् वाहनमाहितात् वाहनमाहितात् पानन्देशे वा भावकरणयोः प्रातिपदिकान्तनुं विभक्तिषु च एकाजुत्तरपदेणः कुमति च उपसर्गादसमासेपि णोपदेशस्य उपसर्गादसमासेपि णोपदेशस्य हिनुमीना आनिलोट नेर्गदनदपथपदगुमास्यति हन्ति याति वातिद्रातिप्साति वपति वहति शाम्यति चिनोति देग्धिषु च नेर्गदनदपथपदगुमास्यति हन्ति याति वातिद्रातिप्साति वपति वहति शाम्यति चिनोति देग्धिषु च निर्गदनदपथपदघुमास्यति हन्ति याति वातिद्रातिप्साति वपति वहति शाम्यति चिनोति देग्धिषु च शेषे विभाषा ककाधावशान्त उपदेशे
शेषे विभाषा तखादाव शांत उपदेशे शेषे विभाषा तखादाव शांत उपदेशे अनितेह अंतः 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 उभौसाभ्यासस्य हन्तेरत्पूर्वस्य वमोर्वा अन्तरदेशे अयनञ्च छन्दसृदवग्रहात् छन्दसृदवग्रहात् नश्च धातुस्थोरुषुभ्यः नश्च धातुस्थोरुषुभ्यः नश्च धातुस्थोरुषुभ्यः उपसर्गात् बहुलम् उपसर्गात् बहुलम् उपसर्गात् बहुलम् कृत्यचः नैर्विभाषा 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 हलश्च इजुपधात् हलश्च इजुपधात् हलश्च इजुपधात् इजादे सनुमः इजादे सनुमः इजादे सनुमः वा निंस निक्ष निन्दाम् वा निंस निक्ष निन्दाम् वा निंस निक्ष निन्दाम् नभा भूपु कमिगमित्यायि वेपाम् नभा भूपु कमिगमित्यायि वेपाम् नभा भूपु कमिगमित्यायि वेपाम् शात्पदान्तात् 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 नशेषान्तस्य पदान्तस्य पदव्यवायेपि शुभ्नादिषु च शुभ्नादिषु च शुभ्नादिषु च स्तोश्च नाश्चुः स्तोश्च नाश्चुः स्तोश्च नाश्चुः ष्टु नाश्चुः ष्टु नाश्चुः ष्टु नाश्चुः धन्यवादः धन्यवादः सर वन क्विक क्वेश्चन 8.4.4 more of a writing style or so for the previous one we don't know maybe it's three seven let me go I think there is an avagrahasana there that the visarka that took an okara right so avagraha is not necessary at this where maybe sir next one 4-5 can you scroll down a little bit if you don't know for the next one I forgot the number one more station so and so yeah right here yeah pari pinyuksha yo asamyayam when you said it separately pinyuksha yo asamyayam but when they have written it pinyuksha yo something put an avagraha so I don't know how that rules work there No, I that time I took a breath. That's why I had to tell it asamyayam. Because if I don't take the breath, piyukshabhyo samyayam api, that is the correct pronunciation. I had to break it because I took a breath there. Which is why I told asamyayam api. So piyukshabhyaha asamyayam api. The purna, one type of writ. Piyukshabhyo asamyayam api if I take breath there
Piyukshabhyo, if I tell together, Piyukshabhyo Sanyayam Api. Piyukshabhyo Sanyayam Api. That's all. Avagraha is required there. And if you tell together, we should not pronounce the akara there. Never. If you break there for a breath or something, you pronounce akara there. That means you are making the sandhi.